शतदूषणीस्थ श्रीहयग्रीवस्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः तार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। समाहारः साम्नां प्रतिपदमृचां धाम यजुषाम् लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादर्पक्षुभ्यत्कलिकथककोलाहलभवम् हरत्वन्तर्ध्वान्तम् हयवदनहेषाहलहलः। हयग्रीवसुधासिन्धुहर्षहेषारवोर्मयः जयन्ति वादवेलान्तक्षिप्तबाह्यकुदृष्टयः। सम्प्रज्ञातस्थितिमधिगते निर्विकल्पे समाधौ शान्तावद्यं स्तिमितबहुलानन्दसन्दोहमन्तः। यत्तद्ब्रह्म स्फुरति यमिनां पूर्णषाड्गुण्यरूपम् सा मे नित्यं हृदि हयमुखी देवता सन्निधत्ताम्। यदात्मानो वेदा यदनुगुणवर्णाकृतिजुषः प्रमाणं यत्रैते नियतमपरिच्छेद्य विभवे। य एषामाहर्ता दनुजमथनो वाजिवदनः स मे देवः श्रीमान् विदलयतु सम्मोहमखिलम्। अबाधादध्यक्षप्रभृतिमिति वर्गेष्ववधृतम् शरीरं यस्येदं जगदखिलमन्तर्यमयितुः स मे तर्कैरेतैर्निजविभवलुण्ठाकमथनैः प्रसीदत्वासीदन्निगमशतसीमा हयमुखः। अज्ञानसन्तमसमाश्रयणोन्मुखानाम् संवित्प्रदीपमहसा सहसा निरुन्धन् विद्या स्वयंवरपतिर्व्यपहन्त्वविद्याम् सर्वानुभूः स भगवान् पुरुषोत्तमो नः। विदितमनुवदन्तो विश्वमेतद्यथावत् विदधति निगमान्ताः केवलं यन्मयत्वम्। अविदितबहुभूमा नित्यमन्तर्विधत्ताम् हयवरवदनोऽसौ सन्निधिः सन्निधिं नः। हयमुखमुखैस्तत्तद्रूपैरकर्म विनिर्मितैः उपदिशति यस्तथ्यं पथ्यं सतामवसीदताम्। जननपदवीयाता यातश्रमापहरां धियम् जनयतु स मे देवः श्रीमान् धनञ्जय सारथिः। नमस्त्रेधा विभक्तानामात्मनामन्तरात्मने ब्रह्मणे हयवक्त्राय बन्धमोक्षैकहेतवे। य एको दुर्लङ्घ्य त्रिगुणनिजमाया निगलितैः विचित्रैः क्षेत्रज्ञैर्विहरति सरोजा सहचरः। जगत्सर्गक्षेमक्षपणपरिकर्मेण महिमा दयालुर्देवोऽसौ तुरगवदनस्तारयतु नः। अनन्यानां पुंसाम् अनवधिकभक्तिस्थितिजुषाम् अविद्याध्वंसो यच्चरणवरिवस्या परिणतेः तदेकं सत्संवित्सुखमवधि दूरीकृतगुणम् हताशेषावद्यं हयवदनमीडीमहिमः। हताशेषक्लेशा निरवधि महानन्दधनिनो वयं भूयास्मेति स्थिरमनघवर्त्मन्यधिकृताः। अनाघ्रातद्वन्द्वा हयमुखपदद्वन्द्वरुचयः स्वदन्तां मे सन्तश्रुतिजलधिमुष्टिन्धय धियः।